विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानंद स्वरूपिणी। त्वं च ब्रह्मादि देवानाम् अंबिके जगदंबिके। त्वं साकारे च गुणतो निराकारे च निर्गुणात्। मायया पुरुषस्त्वं च मायया प्रकृति स्वयं। तयो परं ब्रह्म परं त्वं बिभर्षि सनातनी। वेदानां जननी त्वं च सावित्री च परात्परा। वैकुंठे च महालक्ष्मी सर्वसंपत् स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः। स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले। नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता। सर्वशस्य स्वरूपा त्वं सर्वैश्वर्य विधायिनी। रागाधिष्ठातृदेवी त्वं ब्रह्मणश्च सरस्वती। प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं।